नागादिरोगान सततान शतकान अशेषकाय प्रस्तुतान शेषान औत्सुक्यमुवा अर्पितान जगान यो उपवैद्याय नमोऽस्तु तस्मै शरीरजानं दोषानां क्रमेण परमौषधं वस्तितिरेकोपमनं तथा तैलभूतं मधु आढ्यरोगी विषर्वशो ज्ञापकः सर्वमानवी बहुकल्पं बहुगुणं सम्पन्नं योग्यौषधम् अनुरक्तः शुचिदर्शो बुद्धिमान् परिचारकः विषकल्पने उपस्थाता आरोगी पार्थदुष्टयं चिकित्सितस्य निर्दिष्टं प्रत्येकं तच्चतुर्गुणं सक्षसितात् शास्त्रार्थ दुष्टकर्माशुचे दुष्टक मासे त्रिसंख्ये मार्गाद्वय क्रमात् षड्भुजः स्मृतः शिशिरोद वसन्तश्च ग्रीष्मो वर्षा शरदिमा शिशिराद्य स्थितिस्तैस्तु विद्यादयनमुत्तरम् आदानं च तदागत्ये नूनं प्रतिदिनं बलम् वेगानन्दहरे दिनमुद्रशवतुडशितां निद्राकाशश्रमश्वास जृम्भा शुच्छदिरेजसामः रोगाः सर्वापि जायन्ते वेगो निरधारणैः निर्दिष्टं साधनं तत्र पुरिष्टं येतु तानप्रति दोषा कदाचित् रूप्यन्ति लौहनपाचनैः येतु संशोधने शुद्धामृतेषां पुनरुद्भवः त्यागः प्रज्ञापराधानाम् इन्द्रियोपशमः स्मृतिः त्यागः प्रज्ञापराधानाम् इन्द्रियोपशमः स्मृतिः भेषजशक्ती ते पत्यमहारे भुवनं प्रमाथ षष्टिशाली गोधूम मुद्दमासुदादिः त्यागः प्रज्ञापराधानाम् इन्द्रियोपशमः स्मृतिः देशकालात्मविज्ञानं सद्वृत्तस्य अनुवर्तनम् अथर्वगीता शान्तिः प्रतिकूलग्रहर्जनं भूताद्य स्पर्शमुपायो निर्दिष्टं च पृथक् पृथक् शान्तिरामविकाराणां भवतीत्वक्तर्पणात् त्रिविधे दोषे तत् समीक्षे प्रयोजे पक्वाशकटी सक्ती शोधराती स्पर्शेन्द्रियं सानुपातस्य तत्रापि पक्वादानं विशेषतः नादिरत्र आमाशयो स्वेदोलसितारुधिरमृसः दुर्गस्पर्शनं च वित्तस्य नादिरत्र विशेषः उग्रकण्ठशीरः क्रोम पर्वण्य आमाशयोरसः वेदोघ्राणं च जिह्वाच्च कफस्य सुतरामूलः चय एव चयदोषं कुपितं त्वं विरोधयान् चयैव जयदोषं कुपितं त्वविरोधयान् उत्साह उच्छ्वास निश्वास चेष्टा वेग प्रवर्तनैः हिताहितं सुखं दुःखम् आयुष्यस्य हिताहितं मानवस्य च योत्रक्तम् आयुर्वेदस्य उच्यते इदानीं माधवः श्रेष्ठः पुत्रस्थाने तु वाक्पटः शारीरे सुश्रुतः श्रेष्ठचरकस्तु चिकित्सिते विकारोधातु वैषम्यं साम्यं प्रभृतिरुच्यते सुखसौम्यकम् आरोग्यं विकारो दुःखमेव च क्वचित् धर्मः क्वचित् मैत्री क्वचित् अर्थः क्वचित् दशः कर्माभ्यास क्वचित् चेति चिकित्सा नास्ति निष्फलः व्यायामकुष्मतीक्ष्णैः अहितचरणात् अपि कोष्ठच्छाका अस्ति मर्माणि दुर्गन्वानुमावृत्यस्य च कुष्मनोल्पबलत्वेन धातुमाद्यं पातितं सुष्ठामाशयकधर्मसमामं प्रचक्षते प्राणायामयुक्तेन सर्वरोगक्षयो भवेत् अयुक्ताभ्यासयोगेन सर्वरोगस्य सम्भवः निमनं लेखो स्नेहो धातूने करोत्पादकं धातूनां श्रेष्ठकर्मात् धातूनां श्रेष्ठकर्मात् स्फुटम् छान सादरीकरण होणार. नागादिरोगान् सत्तान् शक्तान् शेषकाय सुतान् शेषान् औत्सुक्यमोहारतीराज्यभानु उपवैद्याय नमोऽस्तु तस्मै शरीरजानां दोषाणां क्रमेण परमौषधं वस्तिर्निर्णयकोपगुणं तथा तैलं घृतं श्रीधैर्यात्मादिविज्ञानं मनोदोषौषधं परं विषग्रव्यानुपस्थातः रोगी पादोषविषयं चिकित्सितस्य निर्दिष्टं प्रत्येकं तच्चतुर्गुणं दक्षसितात् शास्त्रार्थो दुष्टकर्माशु चिकित्सं बहुकल्पं बहुगुणं सम्पन्नं योग्यमौषधम् अनुरक्तो शुचिर्दक्षो बुद्धिमान् परिचारकः अर्थोरोगी विषग्रशो ज्ञापकः सत्त्ववानपि मासे त्रिसंख्ये माघाते क्रमात् षड्भुजः स्मृतः शिशिरो अथवा सन्तैश्च ग्रीष्मो वर्षा शरदहिमा शिशिराद्य
रोगाः सर्वेऽपि जायन्ते वेगोदीर्णधारिणी निर्दिष्टं साधनं तत्र भूयिष्ठं हेतुतान् प्रति दोषः कदाचित् कुप्यन्ति जीता लङ्घनपाचने हेतुसंशोधने शुद्धां प्रतीक्षां पुनरुद्भवः भेषजक्षपिते पथ्यम् आहारे गुणक्रमात् शारीषष्टिकगोधूममुदकमांसभृतादिति यागः प्रज्ञाग्राधानां इन्द्रियोपशमः स्मृति देशकालात्मविज्ञानं सद्बुद्धस्यानुवर्तनम् अथर्ववित्ताशान्ति प्रतिकूलग्रहार्चनं भूतादिस्पर्शनोपायो निर्दिष्टं च पृथक् पृथक् अनुत्पत्ते समासेन विधिरेषं प्रदर्शितं विभागं तु विकाराणां उत्पन्नानां च शान्तये नित्यमिता आहारविहारस्य विसमीक्षकारि विशेषवासक्तं दाता समं सत्यपरः क्षमावान् आप्तोपसेवि च भवत्यरोगः लघूनाम् अल्पसौहित्यं लघूनां लघुतृप्तता मात्राप्रमाणनिर्दिष्टं सुखं यावत् विजीर्यति जीर्णाशने तु भविष्यत्यं युज्यादस्तब्धदुर्धरे दोषस्य स्वस्य पापार्थम् अग्निसन्तुक्षणाय च शान्तिरामविकाराणां भवति त्वपतर्पणा त्रिविधं त्रिविधे दोषे तत्समीक्षं प्रयोगे दोषधातुमलामूलं सदालेन स्थितं चलः उत्साह उच्छ्वास निश्वास चेष्टा वेगप्रवर्तने सम्यगत्ता च धातूनां पक्षाणां पाठनेन च अनुग्रहस्य विकृतो इत्थं पक्पुष्पदर्शने विचित्रभावे भादिक्षवृतं मार्गवे श्लेष्मास्तिरत्वस्तिकल्प सन्धिबन्धक्षमादिभिः पीडनं जीवनं लेखः स्नेहो धारणपूरणिः गर्भोत्पादश्च धातूनां श्रेष्ठकर्मग्रमास्मृतम् ओजस्तेजो धातूनां शुक्रान्तानां स्मृतं वृद्धस्थम् अपि व्यापी देहस्थितिनिबन्धनं स्निग्धं सोमात्मकं शुद्धं विशदलोहितपीतकं यन्नाशे नियतं नाशो यस्मिन् तिष्ठति तिष्ठति निष्पद्यन्ते यद्भोगभवा विविधा देहसंश्रया शोकश्रमादिभिः विभेति दुर्बल अधीक्षणं ध्यायति वेदितेन्द्रियम् उच्छाय दुर्मणावृक्षो भवेच्छामतितलक्षये जीवनीयौष्णक्षीररसातस्तत्र भीषकम् ओजो वृद्धो हि देहस्य तुष्टिपुष्टिवलोदय च एव जैन दोषं कृतं तु अविरोधयं सर्वकोपेकर्यान् शक्षेषदोष अविरोधयं प्रयोगक्षमेत् व्याधिकेकयो अन्यमुदीरयेत् नासु विशदु शुद्धस्तु शमेत् धर्मप्रोक्षोपयेत् व्यायामुष्णस्तैष्ण्यात् अहित आचरणादपि दोषशाखास्ति कर्माणि कृतत्वान् मारुतस्य च दोषायां तथा देव्यं श्रोतोपरिशोधनात् क्रुद्ध अभिषङ्गनात् पाकात् दोष्णमायोषिग्रहात् उष्मणो अल्पबलत्वेन धातुमाध्यमपाठितं दुष्टमामाशयितं रसमामं प्रचक्षणे अन्ये दोषेभ्यो एवादिदुष्टेभ्यो अन्योन्यो दुःखिनात् भूद्रव्यभूविषस्यैव वदन्तामस्य सम्भवः आनेन सम्पृक्ता दोषा दुष्टाश्च दूषिता सामान्यत्वपदिश्यन्ते ये च रोगास्तदुद्भवः सर्वदेह प्रविस्कृतान् सामान् दोषान् निर्हरेत् लीनान् धातुषु अनुत्कृष्टान् फलादा मात्रसान्निभः आश्रयश्च लीनाशाय मे सुखोऽधिहरत्वत् शोधने पाचने विपरे स्नेहिस्तान् शोधेश्च परिकृतान् शोधने काले यथा सन्नं यथा बलं पक्वाश्रितवे शक्तिस्रोत्रासि स्पर्शेन्द्रियं स्थानवादस्य तत्रापि पक्वाधानं विशेषतः नाभिरामाशस्य दुरस्पर्धिरन्द्रस्वरूपस्पर्शं च वित्तस्य नाभिरद्र विशेषतः पूरवकशीरः पूरवपर्वाण्यामाशोरसः वेदोग्रहणं च जीवाच्च बफस्य सुतराङ्गूलः यदिरेतु निर्दोषान् पञ्चधा शोधनं च ततं निरोहवन्नायश्रेवस्य विस्मृति सीताहितं अतिशय सुंदर सादरीकरण उत्कर्षा. Good afternoon everyone. I am Prachi Praveen Jadhav, second year GMA student from Dr. Deepak Patil Ayurvedic Medical College, Borpade, Panaar. रागादि रोगान सत्तानुशक्तान शेषताय प्रसूतान शेषान औत्सुक्यमोह अर्पितान जगान यो अपूर्व वैद्याय नमोऽस्तु तस्मै शरीरजानां दोषानां क्रमेण परमौषधं वस्तिविवेकोपमनं तथा तैलं कृतमधुधैर्यात्मादिविज्ञानं मनो औषधोक्षदं परं विषद्रव्यान् उपस्थाता रोगी पादचतुष्टयं चिकित्सकस्य निर्दिष्टं प्रत्येकं तच्चतुर्गुणं दक्षसिद्धार्थ शास्त्रार्थ दुष्टकर्मासु चिकित्सक बहुकल्पं बहुगुणं सम्पन्नं योग्य औषध अनुरक्त सुचितक्ष बुद्धिमान परिचारक आढ्यरोगी विषवश्च ज्ञापकः सत्त्ववानपि मासे द्विसंख्ये माघाते हि क्रमात् षडृतः वसन्त शिशिरोऽथ वसन्तश्च ग्रीष्मो वर्षा शरदिमा शिशिराद्यस्य विस्तरेषु विद्यादयनं उत्तरम् आदानं च तदा तत्ते नृणां प्रतिदिनं बलं वेगानधारे येत्वात् विन्मुद्रक्षौत्सुदा निद्राकाशश्रमश्वास जृम्भा शुचर्विरेतसा रोगाः सर्वेऽपि जायन्ते वेगोदीर्णधारणे निर्दिष्टं साधनं तत्र भूमिष्ठं येतु तान् प्रति दोषा कदाचित् कुप्यन्ति जिता लङ्घनपाचने येषु संशोधने शुद्धा न तेषां पुनरुद्भवो भेषजक्षपिते पथ्यम् आहारे भ्रूहणं क्रमात् शालीषष्टिकगोधूममुदकमांसवृतादिभिः त्यागप्रज्ञापराधानाम् इन्द्रियोपशमः स्मृतिः देशकालात्मविज्ञानं सद्वृत्तस्यानुवर्तनम् अथर्वविहिता शान्ति प्रतिकूलग्रहाचनं भूताद्यस्पर्शनोपायो निर्दिष्टश्च पृथक् अनुत्पत्ते समासेन विधिरेषः प्रदर्शिता निजागतु विकाराणाम् उत्पन्नानां च शान्ते नित्यमिताहार विहारसेवी समीक्षकारि विशेषसक्तं दातासमः सत्यपरक्षमावान् आप्तोपसेवि च भवति रोगः गुरुनामर्गसौहित्यं लघुनाम्नातितृप्तता मात्राप्रमाणं निर्दिष्टं सुखं यावत् विधिरेति जीर्णाशने तु वैशिष्ट्यं निर्जातशब्दगुरुदरे दोषशेषस्य पाकात् अग्नेः सद्दुःखदायी च शान्तिः रामविकाराणां
भवतीतु अपकल्पना त्रिविधं त्रिविधे दोष एकत समीक्षां प्रयोजयेत् दोषधातु मलामूलं सदा देवस्य तंचल उत्साह उच्छ्वास निश्वास चेष्टा वेग प्रवर्तने सम्यक्त्याचे धातूनाम् अक्षाणां पाठवेन च अनुगृह्णात् विकृतः पित्तं भक्तिष्व दर्शनी शुद्धकृत रुचिप्रभा मेधादि शौर्यतनु माधवी श्लेष्मा स्थिरत्व स्निग्धत्व सद्दिबद्ध क्षमा आदि ओजस्तु तेज धातूनां शुक्रान्तानां करं सुगम देहस्थमपि व्यापि हृदयस्थमपि व्यापि देहस्थिति निबंधन स्निग्धसोमात्मकं शुद्धं ईशितलोहित पित्तकं यत्नाशिनी यतं नाशो यस्मिन् तिष्ठति तिष्ठति निष्पद्यते यतो भाव विविधा देह संशय ओजक्षीयत कोप शुद्ध ध्यान शोकश्रम आदि विद्युत दुर्बलो अभीक्षणं ध्यायति व्यतितेन्द्रिय भूषाय धर्मनारुक्षो भवेत् क्षामच ततक्षे जीवनीय औषध क्षीर रसाद्यास प्रवेशन ओजो वृद्धो हि देहस्य तुष्टि पुष्टि बलोदय पक्वाशय कटिसक्ति श्रोत्रास्ति स्पर्शेन्द्र स्थानं वातस्य तत्रापि पक्वाधानं विशेषता नाभिरामशय स्वेदोलसिका रुधिरं रसं मृगस्पर्शनं च पित्तस्य नाभिरत्र विशेषता उरकण्ठ शिरग्लम पर्वण्यामाशयो रस मेघघ्राणं च जीवाश्च कपस्य सूत्राम्बुरः चय एवं चय दोषं कुपितं तु अविरोधयतेन सर्वकोपं ददीया संशेष दोषः विरोधते प्रयोगः शमेन व्याधि एकं यो अन्यं कुदीयते स नासो विशुद्ध शुद्धस्तु शमेद्यो न कोपे व्यायामादुष्णतैक्ष्ण्यात् अहिताशनादपि कोष्ठशाखा अस्ति मर्माणि ऋतुत्वात् मारुतस्य च दोषायन्ति तथा केवल श्रोतमुख विशोधनात् वृद्ध अभिशोधनात् पाकात् कोष्ठवायुश्च निग्रह उष्मने अल्पबलत्वेन धातुमाद्यम् अपुष्टं दुष्टमामाशयत तम्रस आमं प्रचक्षते अनेदोषभ्य एव अतिदुष्टेभ्य अनन्यमूर्छनात् को द्रव्यभ्य विषस्यैव वदति आमस्य सम्भवः आमेन तेन सम्पृक्ता दोषा दुष्टात् दूषिताः सामायित्युपतिष्ठन्ते ये च रोगाः उद्भवः सर्वदेह प्रविस्तृतान् सामान्यदोषान् निर्हरेत लीनान् धातुषु अनुकृष्टान् फलात् आमादरसात् आश्रयस्य हि नाशाय ते दूर निर्हरेत्वतः पाचने दीपने हि तान् स्वेदेश्च बलिष्ठुतान् शोधयेच्च शोधने हि यथा काले यथा कालं यथा बलम् यदुदीर्यत बहिः दोषान् पञ्चदाशोधनं तत् निरुहो वमनं काय शिरोरेक अस्त्र विस्तृति हितायितं सुखं दुःखम् आयु तस्य हितायितं मानं च तच्च यत्रोक्तम् आयुर्वेदः स उच्यते निदाने माधव श्रेष्ठ सुप्रस्थाने तु वाग्भट शारीरेषु श्रुत श्रेष्ठ चरकत्सु चिकित्सते क्वचित् धर्म क्वचित् मैत्री क्वचित् अर्थ क्वचित् यश कर्माभ्यास क्वचित् चिकित्सा नास्ति निष्फला विकारो धातु वैषम्यं साम्यं प्रकृतिरुच्यते सुख सौख्यम् आरोग्यं विकारो दुःखम् एव च आदित्यस्य नमस्कारं ये कुर्वन्ति दिने दिने जन्मांतर सहस्रेषु दारिद्र्यं न उपजायते प्राणायामेन युक्तेन सर्वरोगक्षयो भवेत् अयुक्ताभ्यास्य योगेन सर्वरोगस्य सम्भवः नैर्मल्य भावशुद्धिश्च विना स्नानं न युज्यते तस्मात् कार्यविशुद्ध्यर्थं स्नानम् आदौ विधीयते अजिने पेशिनं वारि जन्ने वारि बलप्रदं भोजने च अमृतं वारि भोजनान्ते विषवणम् अत्यमुं पानान् विपच्यते उत्कृष्ट सादरीकरण प्राची अमर हनुमान शुभमध्याह्न मम नाम अमर अस्ति अहं BMS प्रथमवर्ष छात्र अस्ति अहं शान्ताबाई शिवशंकर रेड्डी आयुर्वेदिक हॉस्पिटल एंड कॉलेज नगरे पठामि रागादिरोगान् सततानुशक्तान् शेषाय प्रस्थान शेषान् औत्सुक्यमोहारतीताजिगहनं यो पूर्ववैद्याय नमोऽस्तु तस्मै शोधनैशमनं चेति समासादौषधं विदा शरीरजानादोषाणां क्रमेण परमौषधं बस्तिविलेपवमनं तथा तैलं मृतं मधु दीधर्यात्मादिविज्ञानं मनोदोषौषधं परं विषद्रव्यानुपस्ताता रोगिबाधचतुष्टयं चिकित्सितस्य निर्दिष्टं प्रत्येकं तच्च चतुर्गुणं दशकिस्तार्थशास्त्रार्थो दुष्टकर्मासु चिर्विशत् बहुकल्पं बहुगुणं सम्पन्नं योग्य औषधम् अड्यरोगी विषवश्व ज्ञापक सत्वानपि मासिके संख्यमाख्याते क्रमाते षड्रुतस्मृतः शिशिरोतवसन्तस्य ग्रीष्मवर्षास्य रतिमाः शिशिराध्यास्य विस्तरेतु विद्याधनेनमुत्तरम् आदाने च तदादत्ते नृणां प्रतिदिनं बलं वेगान् धारयेत् वाक् विमुद्र शौत्ररक्षतां निद्राकाशे श्रमश्वास जृम्भाशुच्छदिरेतसां रोगाः सर्वेपि जायन्ते देहोदीर्णधारणे निर्दिष्टं साधनं तत्र पुरुषं येतु तान् प्रति दोषा कदाचित् कुप्यन्ति चितालङ्घनपाचने ये तु संशोधनेषु तान् तेषां पुनरुद्भव वेदचक्षति ते पथ्यम् आहारे गृहणं क्रमात् त्यागप्रज्ञापराधानाम् इन्द्रियोपशमस्मृताः सन्ति एष कालात्मविज्ञानं सदृत्तस्यानुवर्तनं तत्र विविधा शान्ति प्रतिकूलग्रहार्चनं भूतादिस्पर्शनोपायो निर्दिष्टस्य पृथक् पृथक् अनुत्पत्ते समासेन विधिरेष प्रदर्शितः निजागन्तविकाराणाम् उत्पन्नानां शान्तेये नित्यं हिताहार विहारसेवी समीक्षकारी विशेषसक्त दाता समन सत्यपरक्षमावान् आप्तोपसेवी च भवत्यरोग गुरुणामर्धसोहित्यं लवणं नातितृप्तता मात्राप्रमाणं निर्दिष्टं सुखं यावद्विजिर्यति न्यन्यादिपि चेतेषा विभ्रमः सातुरं जन्मासने तु वैषज्यं युञ्जात शब्दगुरुदरे दोषशेषस्य पाकार्थम् अग्ने सन्तुक्षणाय च दोषधातु मलामूलं सदा देहस्य तैचलः
उत्साहश्वास निश्वास जशा वेग प्रवर्तने सम्यक त्याच्या धातूनाम अक्षांना पाठवेन च अनुवृणाति विकृत चित्तं भक्तिस्म दर्शने शुत्रुरुचि प्रभा मेधादि शौर्य तनुमार्दवे श्लेष्मास्थिरत्व स्निग्धत्व सन्धिबन्धक्षमादिभिः ओजस्सु तेज धातूनां शुक्रान्तानां परस्पृतं हृदयस्थमपि व्यापी देहस्थिति निबन्धनम् क्रीडनं जीवनं लेपो स्नेहोदाहरणपूरणे गर्भोत्पादस्य धातूनां श्रेष्ठकर्मं क्रमास्पृतं स्निग्धं सोमात्मकं शुद्धं मीशलोहितकीटकं यन्नाशे नियतन्नाशो यस्मिन् तिष्ठति तिष्ठति निष्पद्यन्ते तोभावा विविधा देहसंशयाः ओजस्येतकोपशुद्ध्यानश्लोकशमादिभिः विवेकी दुर्बलोवीक्ष्णं ध्यायति व्यतितेन्द्रियः दुच्छाय दुर्मना रुक्षो भवेत्सामक्षतक्षे रसाद्य जीवनीयोषधक्षीर रसाद्य तत्र भेषजम् ओजोवृतो हि देहस्य कृष्टिपुष्टिबलोदयः पक्वाशयगतिशक्ति श्रोत्रस्ति स्पर्शनेभ्यः स्थानं वातस्य तत्रापि पक्वादानं विशेषतः नाभिरामाशयस्वेदो रसिकारतिरं रस दुर्गस्पर्शने च पित्तस्य नाभिरत्र विशेषतः पुरःकण्ठशिरक्लोम परवान्यामाशयोरस मेधोघ्राणे च जिह्वा च कफस्य सुतरामुरः च एव जयदोषं कपितं कोऽविरोधयन् सर्वकोपे बलीयासं शेषदोषाविरोधतः व्यायामादुष्मनत्यस्नादहिताचरणादपि पश्चाच्चकातिमर्माणि दुतत्वान् मारुतस्य च अन्ये दोषेभ्य एवाति दुष्टेभ्यः दण्डं मूर्छनात् प्रयोगसमये व्याधिमेकं योन्यमुदीरयेत् नासो विशुद्धशुद्धस्तु शमेत्य नोपोपयेत् च एव जयदोषं कपितं तो विरोधयन् सर्वकोपे बलीयासं शेषदोषाविरोधतः हिताहितं सुखं दुःखमायितस्य हिताहितमानयितस्य प्रक्तमायुर्वेदसो उच्यते निधाने माधवश्रेष्ठ सूत्रस्थाने तु वाक्पट शारीरे शिवश्रुतश्रेष्ठ चरकस्तु चिकित्सिते प्राणायामेन युक्तेन सर्वरोगक्षय भवेत् अयुक्ताभ्यासयोगेन सर्वरोगस्य सम्भवम् आमेन तेन सम्पृक्ता दोषा दिशा च दूषिता सामायित्युपदिश्यन्ते खूप छान सादरीकरण अमर. तर पुढील स्पर्धक आहे ज्ञानेश्वर लक्ष्मण राणव. माझं नाव ज्ञानेश्वर लक्ष्मण राणव. एस टी पाटील आयोजित रागागिरो मानसिकतांशक्ताना शेषिताय पुस्तकांशेषान् औत्सुक्यमवारज्ञानज्ञानयो पूर्ववद्याज्ञानयुक्तिकस्मि शरीराणां दोषाणान्तरं परमांशनं वस्तियोगमनं तथा तैर्यकुमं दीदरे आत्माज्ञानं मनोदोषाशुरकरं निषेधनं पश्चात्साहोगी बालसमुद्रे श्रीसस्तुनेत्रिक्षं तत्तिक्तकुर्मः दक्षिणेतातशास्त्रार्थो परमाशुशिरिष्ट रोगकल्पं रोमन्नं संपन्नं विद्वांसनं अनुवसतिनिभक्तो बुद्धिमानपरिशालः आद्योगिविषन्नगो आद्योगिविषन्नगो नाथदास्तुवानि मासे विसंगमादाद्यैः शिशिरागतियुक्तेतु विद्यामय उत्तरम् शिशुरतो सन्तस्य विष्णुवर्षाशरधीमः नुनामर्तिसंयुक्तं यमुनानातिमुक्ता अर्थप्रमाणीयसंस्कृतं यावत् योजयति पक्वाशक्तिशक्तिदोषास्तिप्रसन्निन्दरे स्थानमात्रस्य तत्रापि पक्वाहनविशेषः किन्तु पक्वसुन्दरशरीरसूत्रपूजनशिखरान्नदादिशमः मूलकण्ठ क्षीरपूर्णपरमाण्यामाशोदश मेधुगणानं श्रीवस्य तपस्य सुतरानुवरः व्यायामतुष्णदक्षिणत्रयैकाचरणादपि स्वस्य जातास्ति मर्माणि दुःखमार्गेषु दोषाय तत्रातेभ्यः श्लोकमुकुञ्जनाते हितैकं सुखं दुःखम् आयुष्यस्य हितैकं मानुक्यस्य प्रोक्तम् आयुर्वेदे स उच्यते निधाने माधवश्रेष्ठसूत्रस्थाने तु वाक्पटः शारीरिषु शुद्धश्रेष्ठचरकस्तु चिकित्सते विकारधातुवस्मिन् साम्यं पठ्योच्यते सुखसंज्ञार्थं दुःखमयोजते आदित्यस्य नमस्कारं ये कुर्वन्ति देहे जन्मान्तरसहस्रेषु दारिद्र्येणोपजायते अत्यनुबीजमुवारी यज्ञवारी बलप्रदं भोजनं चामृतमुवारी पक्वाशयकति शक्तिश्रोत्रस्तपशनीः स्थानमात्रस्य तत्रापि पक्वादानं विशेषतः दोषात् मनामनंतस
दोषधातमनामनं चञ्चल उत्साहोत्सवाच विश्वासचेष्टा वेगप्रवर्तते सम्यक् धातूनामक्षरेण पाठनीयस्य चित्तप्रदोषमलसमये श्लोकप्रभुः प्रमाणिकादिश्वरप्रभुर्मारतेव श्लेष्मतिरत्वनित्यगो संधिभंग समाधिः ओजस्तु धातूनां शुक्रान्तं परस्मृतं किंचं सोमात्मकं शुद्धं विशतद्वैतपीतिनं निष्पन्नतेतु भावात् विविधते संशयात् वेगान्नधाय गुरुवात्तविमुक्तो शोभुकिराम निराकारसमश्वास जन्वा सर्वैति साम रोगा सर्वैति जायन्ति वेगो दिगन्धारणे गीतालिङ्गनपाशने दोषागतस्य कुप्यन्ति गीतालिङ्गनपाशने एतु संशोधनं सुखं न तेषां पुनरुद्भवः छान सादरीकरण लक्ष्मण. माझं नाव नेहा गजानन शिंदे, प्रतिपंच लायब्ररी मेडिकल कॉलेज PMC सेकंड इयर. प्रागारी रोगांचं तथानुशक्तानं शेषकायाचं सुतानुशेषानं सुख्यमोहारती राज्यमानं योगरोगत्याय नमोस्तस्मै शरीरजानं दोषानाक्रमेण परमौषधं वस्तिविरेकवमनं तथा तैलकृतं मधु विधेर्यात्मनि विज्ञानं दोषपरमौषधं विश्वकर्मानुपस्थाप्य रोगी बाधित दृष्ट्या चिकित्सितं योगिष्टं प्रत्येकं चक्षुरुग्णं तक्षसितार्थशास्त्रार्थ दुष्टकर्मासुचिर्विषं बहुकल्पबहुगुणं सम्पन्नं योग्यम् औषधम् अनुरक्तसुचिरदक्षभूतिमानपरिचारं आयुर्वेदविषयकोश ज्ञापकसत्वान् विमासद्विसंख्ये मार्गादिरेकमातशरवृतवसुन्ता शिशिरवतवसन्तसदृष्णवशाशरधीमः शिशिरालित्रिपिस्तेतु विद्यालयनमुत्तरम् आदानं च ददालतेन प्रतिदिनं बलवेगानधायत्वातं मुद्रक्षवतु तक्षुणां निद्राकामश्रमश्वासजं भाषिष्वद्रेतसां रोगासरोऽपि जायन्ते वेगोद्गुणधारणैः निर्दिशंसाधनन्तर्भूष्टमेतुकानप्रति दोषागदाचित कोट्यन्ति गीतालङ्घनपाशने ये तु संशोधने शुद्धं न तेषां पुरतः दोषजस्यपि ते पथ्यमाहारे ब्रुवणं क्रमात् शालिशचिकगोधूममृगमांसभूतादिभिः त्यागं प्रज्ञापराधानां विद्रोहशमः स्मृतिः देशकालात्मविज्ञानं सदरुद्धस्यानुवर्तनम् अथर्वविहिता शान्तिः प्रतिकूलग्रह अर्चनं भूतादिस्पर्शन उपायो युधिष्ठिरश्च पृथक् पृथक् अनुत्पत्त्यसमासेन विधिरेषणो प्रदर्शितः बीजागन्तविकाराणां उत्पन्नानां च शान्तिः नित्यमाहारविहारस्येऽपि समीक्षकारी विशेषवसक्तः दाता समः सत्यपुरः क्षमावान् आप्तोपसेवी च भवति रोगः गुरूणां मध्यस्थो नित्यं लघूनां न अतिकृत्यता मात्रप्रमाणेन निर्दिष्टं सुखं यावत् विचिर्यति जीर्णाशने तु भेषजं युज्जातस्तब्धहृदये दोषशेषस्य पाठार्थम् अग्नेः सन्दुक्षणाय च शान्तिः आत्मविकाराणां भवति तु अपतर्पणात् दोषधातुमलामूलं सदा देहस्य तं चलः उत्साहोच्छ्वासनिश्वासचेष्टा वेगप्रवर्तनैः अनुगृहाणात् कृतमपि तं भक्तिष्वदर्शनैः शिवकुटरुचिप्रमाणिदातिशौर्यतमार्गविश्लेषणार्थयत्व सिद्धत्वसन्धिमन्दक्षमादिभिः क्रीडनं जीवनलेपः स्नेहोदाहरणं पूरणैः गर्भोत्पदस्य धातूनां श्रेष्ठं कर्मक्रमात् स्मृतम् ओजस्तेज धातूनां शुक्रान्तानां परं स्मृतं हृदयस्थमपि व्यापिनिहस्तिनिबन्धनं स्मितं सोमात्मकं शुद्धं विशदलौकिकपीतकं यत्नाशिर्यतं नाशो तस्मिन् तिष्ठति निष्पद्यन्ते यतो भावा विविधा देहसंशया ओजक्षेत्रे गोपक्षुतध्यानशोकश्रमादिभिः विवेकि दुर्बलोऽभीक्षणं त्रयीभिरेन्द्रियः दुच्छायदुर्मणारुक्षो भवेत् क्षामसुतक्षये जीवने औषधक्षीररसाद्याः तत्र भेषजम् ओजवृद्धो हि देहस्य तुष्टिपुष्टिबलोदयः पक्वाशेखरे सत्यश्रोतासित्वजनेन्द्रियं स्थानवत्यस्य तत्रापि पक्वाधानं विशेषतः
नाभिरामस्य सेविरसिकारदिनम्रसः स्थान दुःखस्पर्शनस्य पित्तस्य नाभिरत्रविशेषतः उग्रवकण्ठशीलक्रोमकर्मण्यामाशूरसः मेघघाणं च जीवास्य कपस्य सुतराङ्कुरः च एव चेत् दोषं कुपितं तु विरोधयन् सर्वकोपे बलीयान्सं श्रेष्ठदोषाभिरोधितः प्रयोगशमयितव्याधिमेकं युवाण्यनुदीरयेत् नासो विशुद्धः शुद्धस्तु शमयेत न कोपयेत् व्यायामात् उष्णतेक्ष्णात् अहितचरणादपि कोष्ठकशाकास्ति मर्माणि धृत्वात मारुतस्य च दोषो याति तथा तेभ्यः स्रोतमुखविशोधनात् हृद्यादभिषन्द्यात् पाकात् कोष्ठं वायोश्च निग्रहात् जीर्णाश अतिशय सुंदर सादरीकरण नेहा. संजय चेंडे. श्यामल संजय झेंडे. Good afternoon everyone. My name is Shamal Sanjay Jhendle, second year BMS student, Dr. Deepak Patil Ayurvedic College, Borpade, Kannada. रागादि रोगान सततानुशक्तान शेषकाय प्रसृतान शेषान उत्सुक्यमोह रतिदानजगवानयो पूर्ववैद्याय नमोऽस्तु तस्मै शरीरजानां दोषानां क्रमेण परमौषधं बस्तिर्विवेकोमनं तथा तैलमृतं मधुविधेयात्मनि विज्ञानं मनोदोषौषधं परं विषक्रमणोपस्थाता रोगी पादचतुष्टयं चिकित्सकस्य निर्दिष्टं प्रत्येकं तच्चतुर्गुणं तच्चतीर्थशास्त्रार्थो दुष्टकर्मासु चिद्विषक् बहुकल्पं बहुगुणं सम्पन्नं योग्य औषधम् अनुरक्तोऽसुचिदक्षो बुद्धिमान् परिचारक आढ्यरोगी विषग्रस्त ज्ञापक सर्वमानपि मासे द्विसंख्ये मागादहि क्रमात् षडऋतुः सन्दाशु शिरोधः सन्तश्च ग्रीष्मो वर्षाचरतिमः शिशिराद्यात्रिविस्तेतु विद्यादायणमुत्तरम् आदानं च तदा दत्ते ऋणां प्रतिदिनं बलं वेगान्तधारयित्वात् विमुद्रं शब्ददृषुदं निद्राकाशश्वासयं वा अश्रुचरिरेकसं दोषा कदाचित् कुप्यन्ते इदारङ्गनपाचनैः येतो संशोधनैः श्रुता न तेषां पुनरुद्भव रोगाः सर्वेऽपि जायन्ते वेगो दीर्घधारणैः निर्दिष्टं साधनं तत्र भूयिष्ठं हेतु तान्त्रिकी भेषजक्षपिते पथ्यम् आहारे भुवनं क्रमच्छालिषष्टिको गोधूम मुदकमांसकृताग्नि त्यागप्रज्ञापराधानाम् इन्द्रियोपशमः स्मृतिः देशकालात्मविज्ञानं सदवृत्तस्यानुवर्तनम् अतर्वणीताशान्ति प्रतिकूलग्रहाचरणं भूताद्यस्पर्शनोपायो निर्दिष्टश्च पृथक् अनुत्पत्ते समासेन विधिरेषः प्रदर्शितः निजागन्तु विकाराणाम् उत्पन्नानां च शान्तये नित्यं हिताहारविहारस्य समीक्षकारी विषयेषु आसक्तः दाता समसत्यपरः क्षमावान् आप्तोपसेवी च भवत्य रोगः गुणानां सौवित्यं लघुनाम्नादितृप्तता मात्रप्रमाणं निष्ठं सुखं यावत् विजयति जीर्णाशने तु परिसर्जं युज्यात् शब्दगुरुउदरेः दोषशेषं पाकार्थम् अग्रे सन्दूषणाय च शान्तिराम विकाराणाम् उत्पन्नानां च शान्तये त्रिविधं त्रिविधे दोषे तथा संच प्रयोजेत दोषदातुं बलामूलं सदा विरसितं चल उत्साह उच्छ्वास निश्वास चेष्टा वेग प्रवर्तनैः सुमयदत्ताच्या धातूनां पक्षानां पाठवेन च अनुगृणते विकृतः पित्तं पक्षस्मदर्शने क्षुतदृढरुचिप्रभा मेधाति शौर्यतनुमार्दवे श्लेष्मतिरतस्मितत्व सन्धिबन्धक्षमादिभिः प्रीणनं जीवनं ते पोस्नेह उदाहरणपूरणे गर्भोत्पादश्च धातूनां श्रेष्ठं कर्मक्रमात् स्मृतम् ओजस्तेजो धातूनां शुक्रात्तानां फलश्रुतं हृदयस्थमपि व्यापि देहस्थितिनिबन्धनं स्निग्धं शोमात्मकं शुद्धं ईशलोहितपीककं यतनाशे नियतनाश्रयस्मिन् तिष्ठति निष्पद्यन्त यतोभावे विदादेह संशयः ओजक्षीरकपोपक्षुतध्यानशोकशमादिभिः जीवनीय औषधक्षीररसत्या तत्र भेषजं पिबेति गुरुकुलो अवीक्षणाध्यायति वदितीन्द्रियं दुष्टायुर्मनारुक्षो भवेदक्षामश्च तत्क्षये ओजोवृद्धिः देहस्य दृष्टिपुष्टिबलोदयः पक्वाशयकटिसक्तिस्पर्जनेन्द्रियं तानवतस्य तत्रापि पक्वाभनं विशेषतः नाभिरामस्य स्वेदोरसिकारोगिनं प्रसवदुःखस्पर्शनं च वित्तस्य नाभिरत्र विशेषतः कुहुरकण्ठशीलगुणोपपर्वण्य आमाशय रसः मेघघ्राणं च जीवस्य कफस्य सुत्राङ्गुर च एव जोतदोषं कुपितं तु अविजोदयनं सर्वकोपे बलीयासं शेषदोष अविरोधः प्रयोगवर्षमेत्यादिविकयो अन्यमुदीयेत न असं विशुद्ध शुद्धस्तु शमयज्ञ कोपयेत व्यायामात् उष्णतेक्ष्णातविताचरणादपि कोष्ठशाकास्ति मर्माणि धृतत्वात् मारुतस्य च रोषायन्ति तथा तेभ्यो स्रोतोमुखविशोधनात् वृद्धाभिषन्नात् पाकात् कोष्ठम् आयुश्च निग्रहात् उष्णेन अल्पबलत्वेन धातुमाध्यम अपचितं दुष्टम् आमाशयगतं रसम् आम प्रचक्षते आमेन तेन सम्पृक्ता दोषा दुष्टाश्च दूषिता सामायित्युपदिश्यते ये च रोगाः सदुद्भवाः अन्ये दोषोभ्यो एव दुष्टेभ्यो अन्योन्यमुच्चनात् गोद्रव्यभिक्षस्य एव वदन्ते आमस्य सम्भवः सर्वदेह प्रविष्टान् सामान्यदोषान् न निर्हरेत
लीनान धातोषु अनुत्कृष्टान फलाद आमाद रसान इव अश्वस्येन आचार्यते स्युः दुर्निरत्वातः पाचने दीपने स्नेहि स्थान स्वेदैश्च परिश्रुतान शोधैश्च शोधने काले यथासन्न यथाबलं यदुदित यत् दोषान पंचदा शोधनच तत निरुह वगुनं कायशुर रेको अस्त्र विस्तृतिः तायतं सुखं दुःखं आयुष्यस्य तायतं मानच तचेत्रतं आयुर्वेदस्य उच्यते निदाने माधव श्रेष्ठ सूत्रस्थाने तु वाग्भटः शारीर शुश्रुतः श्रेष्ठ जरकत्सु चिकित्सते विकारो धातु वैषम्यं साम्य प्रकृति उच्यते सुखसौन्यकम् आरोग्यं विकारो दुःखमेव च क्वचित् धर्मः क्वचित् मैत्री क्वचित् अर्थः क्वचित् यशः धर्माभ्यासः क्वचित् चेति चिकित्सा नास्ति निष्फला आदित्यस्य नमस्कारं ये कुर्वन्ति दिने दिने जन्मान्तरः सहस्रेषु दारिद्र्यं न उपजायते प्राणायामेन युक्तेन न तेषां प्राणायामेन युक्तेन उत्कृष्ट सादरीकरण श्यामल. आता पुढील स्पर्धक आहे सुमंतिनी काकासाहेब पाटील. Good afternoon everyone. Myself Sumantini Kakasaheb Kakade. I am student of BMS first year from Shantabai Shivshankar Aradi Ayurvedic College. यदि वैद्वहितोषान् पञ्चदाशोधनैः च ततनिरुणोगमनं कायोषीदोरेकोऽस्रविसुः जयैव जयदोषं कुपितं त्वविरोधयन् सर्वकोपे बलीयान् संशेषदोषाविरोधः प्रयोगः शमयेत्यादीनैकं योन्यमुदीरयेत् नासविशुद्धशुद्धस्तु शमयेद्यो न कोपयेत् व्यायामादुष्मनस्तैक्ष्णागणिताचरणादपि कोष्ठं चाकास्ति कर्माणि विद्वत्वान् मारुतस्य च तथा तेभ्यः स्रोतो मुखविशोधनात् वृद्धाभिषेदनात् पाकात् कोष्ठं वायोश्च निग्रहात् अन्ये दोषेभ्यः एवाति दुष्टेभ्यो न्योन्यमूर्च्छनात् गोद्रवभ्यो विषस्येव वदन्तामस्य सम्भवम् आमेन तेन सम्पृक्ता दोषादुष्टाश्च दूषिताः सामा इत्युपदिश्यन्ते ये च रोगास्तदुद्भवाः उष्मनो अल्पबलत्वेन धातुमाद्यमपाचितं दुष्टममाशयगतं रसमामं प्रचक्षते असर्वदेहप्रविसृतान् सामान् दोषान् न निहरेत् लीनान् धातुष्वनुत्क्लिष्टान् फलादामाद्रसानिव आश्रयस्य हि नाशाय ते स्युर्दुर्निहरत्वतः उपाचने दीपने स्नेहैस्तान् स्वेदैश्च परिष्कृतान् शोधयेच्छोधनैकाले यथा सन्नं यथा बलं वेगान् धारयेत् वातव्यमुद्रक्षवतृक्षुधां निद्रावासश्रमश्वासजोम्बाश्रुच्छर्दिरेतसां रोगाः सर्वेऽपि जायन्ते वेगोदीरनिधारणैः दोषा कदाचित् कुप्यन्ति जितालङ्घनपाचनैः हिताहितं सुखं दुःखम् आयुस्तस्य हिताहितं मानं च तच्चयत्रोक्तम् आयुर्वेदस्य उच्यते निदाने माधवश्रेष्ठ सूत्रस्थाने तु वाग्भटः शारीरे सुश्रुतश्रेष्ठ चरकस्तु चिकित्सिते आदित्यस्य नमस्कारं ये कुर्वन्ति दिने दिने जन्मान्तरसहस्रेषु दारिद्र्यं न उपजायते अथर्वगीता शान्तिः प्रतिकूलग्रहार्चनं भूताद्यो स्पर्शनोपायो निर्दिष्टश्च पृथक् पृथक् पक्वाशयकटिशक्तिश्रोत्र अस्ति स्पर्शनेन्द्रियं स्थानं वातस्य तत्रापि पक्वाधानं विशेषतः नाभिरमाशय स्वेदो लसिका रुधिरं रसः मृगस्पर्शनं च पित्तस्य नाभिरत्र विशेषतः मूलकण्ठशीलक्रोमपतन्नामाशयो रसः मेदोघ्राणं च जिह्वास्य कफस्य सूतरामूलः भीषकद्रव्यानुपस्तात् पादचतुष्टयं चिकित्सितस्य निर्दिष्टं प्रत्येकं तच्चतुर्गुणं रागादिरोगान् सततानुशतकान् शेषकाय प्रसृतान् शेषान् औत्सुक्यमोहालतीतान् च गानयो पूर्ववैद्याय नमोऽस्तु तस्मै जीवनीय औषधक्षीररसाद्यास्तत्र भेषजम् ओजो वृद्धो हि देहस्य दृष्टिपुष्टिबलोदयः आमेन तेन सम्पृक्ता दोषादुष्टाश्च दूषिताः सामा इत्युपदिश्यन्ते ये च रोगास्तदुद्भवाः दोषादुष्टाश्च देहस्य क्षपिते पथ्यम् आहारे गृहनन्तरमात् शालिषष्टिकगोधूममुद्गमं सुकृतादिभिः ओजस्तु तेजो धातूनां शुक्रान्तानां परं स्फुटम्
वृद्ध ही शीत कोपशुद्धान समाधी. छान सादरीकरण सुमंती.